श्री श्रीगणेश अष्टोत्तरशत्नामावलिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिप्रचोदयात् ॐ गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ द्वैमातुराय नमः ॐ सुमुखाय नमः ॐ प्रमुखाय नमः ॐ सन्मुखाय नमः ओम कृतिने नमः ओम ज्ञानदीपाय नमः ओम सुखनिधये नमः ओम सुराध्यक्षाय नमः सुरारिभिदे नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महन्मान्याय नमः ॐ मृडात्मजाय नमः ॐ पुराणाय नमः ॐ पुरुषाय नमः ॐ पूष्णे नमः ॐ पुष्करिणे नमः ॐ पुण्यकृते नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ओम अग्रगामिने नमः ओम मंत्रकृते नमः ओम चामीकर प्रभाय नमः ओम सर्वस्मै नमः ओम सर्वकर्त्रे नमः ओम सर्वोपास्याय नमः ओम सर्वसिद्धाय नमः ओम सर्वनित्रे नमः ओम सर्वसिद्धिप्रदाय नमः ओम सर्ववंद्याय नमः ओम महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजठराय नमः ॐ ह्रस्वग्रीवाय नमः ॐ महोदराय नमः ॐ मदोत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गलदाय नमः ॐ प्रमुथार्च्याय नमः ॐ प्राज्ञाय नमः मोदाय नमः ॐ मोदकप्रियाय नमः ॐ धृतिमते नमः ॐ मतिमते नमः ॐ कामिने नमः ॐ कपित्थप्रियाय नमः ब्रह्मचारिणे नमः ओम ब्रह्मविदे नमः ओम ब्रह्मवंदिताय नमः ओम जिष्णवे ओम विष्णुप्रियाय नमः भक्तजीविताय नमः ॐ जिन्मन्मथाय नमः ॐ ऐश्वर्यदाय नमः ॐ गुहज्यायसे सिद्धसेविताय नमः ॐ विघ्नकर्त्रे नमः ओम विघ्नहर्त्रे नमः ओम विश्वनित्रे नमः ओम विराजे नमः ओम स्वराजे नमः ओम श्रीपतये नमः ओम वाक्पतये नमः ॐ श्रीमते नमः ॐ श्रृङ्गारिणे नमः ॐ श्रीवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शीघ्रकारिणे नमः ॐ शाश्वताय नमः ॐ शिवनन्दनाय नमः ॐ बलोद्धताय नमः ॐ भक्तनिधये नमः ॐ भावगम्याय नमः ॐ भवात्मजाय नमः ॐ महते नमः ओम मंगलदायिने नमः ओम महेशाय नमः ओम महिताय नमः ओम सत्यधर्मिणे नमः ओम सदाधारा नमः ओम स त्याय नमः सत्यपराक्रमाय नमः ॐ शुभाङ्गाय नमः ॐ शुभ्रुदन्ताय नमः ॐ शुभदाय नमः ॐ शुभविग्रहाय नमः ॐ पञ्चपातकनाशिने नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ विश्वेशाय नमः ॐ विबुधाराध्यपदाय नमः ॐ वीरवराग्रजाय नमः ॐ कुमारगुरुवन्द्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ॐ वल्लभावल्लभाय नमः ॐ वराभयकराम्बुजाय नमः ॐ सुधाकलशहस्ताय नमः ॐ सुधाकर्कलाधराय नमः ॐ पञ्चहस्ताय नमः ॐ प्रधानेशाय नमः ॐ पुरातनाय नमः ॐ श्रीवरसिद्धिविनायकाय नमः वामूर्ध्वे परशुं करे तदितरे दन्तं दधानो निजम् सव्ये चोर्ध्वकरेऽङ्कुशं तदितरे चञ्चदृशं मोदकम् सिन्दूरारुणविग्रहस्त्रिनयनः बालेन दुदीप्तालिका मुक्ता शैलविराजितो गणपति भव्याय भुयनमा ओम निति श्रीगणेश ष्टोतर षट्नामा वलि समाप्ता